Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 To the Lord. Pranams to all the Mahatmas in this session of हरिओम Gita memorizing. हरिओम हरिओम Hari, Hari. Okay, now let's begin. So first 1 to 10, we'll start with Ira. Ira, we'll make little tougher today. Well prepared? Yes. Let us see. Okay, you can start off first. ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुनोत्सादयोगः। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु Yudhi. पाण्डवा Yudhi. I said I'll make it tough. Okay. Bhima Arjuna. भीमार्जुनसमायुधि युधानो विराटश्च पदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् Samaujaschcha. उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकं Saumadatti. सौमदत्तिस्तथैव च अन्ये च बहवः शूराः पदार्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धे शारदाः Amitinjayaha. Little tougher. We'll play little tougher today. Samitinjayaha. Krupascha. उपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च They are not going to ask such tough for you. Okay, so don't worry. We are just playing and practicing. अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूराः Vijottama. विचोत्तम नायका मम Very good. सैन्यस्य संज्ञाथं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च पश्च समितिञ्जयः Bhishmabhirakshitam. भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां Excellent. बलं भीमाभिरक्षितं Bhavan. भवान् भीष्मश्च कर्णश्च पश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये Madarthe. पदार्थे त्यक्तजीविताः Very good. नानाशस्त्रप्रहरणाः सर्वे Nana Shastra. नानाशस्त्रप्रहरणाः सर्वे Praharanaha. That R we have to say full. नानाशस्त्रप्रहरणाः सर्वे Praharanaha. प्रहरणाः Prahara. Keep on saying. Just say it 10 times. Praharanaha. प्रहरणाः Ana also should come nice. Praharanaha. प्रहरणाः Hara. परनाः Naha.
प्रहरणाः, प्रहरणाः not नाः, अणाः, णाः प्रहरणाः. प्रहरणाः Say it 10 times. प्रहरणाः हर, just normal प्रहरणाः हर, just say normal हर, प्रहर, प्रहरणाः णाः, प्रहरणाः. प्रहरणाः Correct. Now say this pronunciation 10 times. Hmm. प्रह प्रहरणाः Hmm. प्रहरणाः प्रहरणाः Hmm. प्रहरणाः Hmm. प्रहरणाः प्रहरणाः हर, प्रहरणाः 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 आनाशस्त्र, नानाशस्त्रप्रहरणाः सर्वे युत्कर्षारदाः व्यूढान्. व्यूढान् Send the pillow to me. द्रुपदपुत्रे Both of you are playing with the pillow, huh? Send the pillow to me. Vyudhan, व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च तव शिष्येण, तव शिष्येण धीमत्र शूरा महेश्वासाः भीमार्जुनसमायुधि द्रौपदेयाश्च, द्रौपदेयाश्च सर्व एव महारथाः very good. विशिष्टाये तानि भोजश्च. Huh? You know it very well, you know. Kunti bhojascha. कुन्तिभोजश्च Bho bho bho. Kunti bhojascha. Bhama prana. कुन्तिभोजश्च Hmm. Purujit. पुरजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः So again, we'll do यथा this again. Kunti bhojascha. कुन्तिभोजश्च Ho पुर ho. कुन्तिभोजश्च पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः यथा Good. मन्युश्च Mahatim. महतीं च मूं Hmm. व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि Balam. युधान् Balam. बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् So balam. Bhishmabhirakshitam. Balam. Bhimabhirakshitam. Both are there. Okay. Raja. राजा वचनमब्रवीत् Hmm. पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा Narapungavaha. नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् पुरुजित् Excellent. कुन्तिभोजश्च Memory is excellent. They don't ask so tough and all. Now we will just see your pronunciation. Start from Dhritarashtra Uvacha. धृतराष्ट्रवाच Just a camera धर्मक्षे down so that I see your mouth and your lip movement. धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय
Sanjay Uvacha. In the competition, what speed you are going to say? You are going to chant it like this only? Then go little slow. Sanjaya Uvacha. Sanjay Uvacha. Drishtva tu Drishtva. Slow down and look at me. Don't do any body movement. You think I'm the judge and today is your competition. Okay. Join your hands. Relax the shoulders. Pull out the chest. Nicely keep the spine straight. Don't do any body movement and constantly look into my eyes only because I am the judge. If you have three judges, look into eyes of all the three judges. Don't look up, down, here and there. Don't do anything. So now this is your competition and slow down the speed. Drishtva tu Pandavanikam. Every alphabet Rasva, Dirgha, Anuswara, let it come out very clearly. Start. Drishtva. Drishtva tu Not Pandavani. dha, not dha. Alpa prana. Drishtva. The. Drishtva tu Pandavanikam. Vyudhan Duryodhanastada. Acharyamupasangамya. Raja Vachanamapravit. Pashyetam Panduputraणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् पुरुजित् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकन्दुशिष्टाये Again. अस्माकन्दुशिष्टाये Asmakantu. Ta is not coming. अस्माकन्दुशिष्टाये तान्निबोधत्विजोत्तम नायका मम सैन्यस्य संज्ञार्थन्तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च पश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तस्तथैव च अन्ये च बहवः शूराः पदार्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे Nana Shastra Praharana. No. Prahar is not there. Prahara. नानाशस्त्रप्रहरणाः सर्वे युक्तशारदाः Yuddha. Power. अपर्याप्तं No. तद Say Nana Shastra onwards again. नानाशस्त्रप्रहरणाः सर्वे युक्तशारदाः Sarve Yuddha and not Sarve Yuddha. सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तन्तिदमेतेषां बलं भीमाभिरक्षितम्. Very good. Excellent. They are not going to stop you anywhere. They will make you say all the 10 verses like this only. So normally it will happen like that. I want you to go still slow. I want you to improve Nana Shastra Praharanaha. It can't be Haranaha. Okay. Don't make any mistake. Especially at Uttamaujascha Viryavan, not to say Purujit. Uttamaujascha Viryavan, Saubhadro should happen immediately. Okay. If you chant like this only perfectly, definitely there is no competitor for you. Spine straight always. Go little more slow. Prahara, that pronunciation. Asmakan tu, that tu should come. That also needs a good pronunciation. Okay, Ira baby? So tomorrow we will have one more round for you and then we will see because that's going to be a final round tomorrow. You'll improve all these and come tomorrow. Stand in front of the mirror and look at yourself
and just see that in the mirror, your reflection is the judge. Look into your own eyes and chant as loud as possible, volume, and spine straight, body straight, not movement and all. And try to bear one small smile, not to be serious, not to show judges you are thinking. They should not come to know at all. They should feel, oh, Ira is so cool. She is memorized and she's so confident. Like this feeling should come. Okay. All these points you will remember and come and chant to me once time finally tomorrow. Yes. Yes. And Saturday, what time is your competition then? 1 to 3 के बीच में. अच्छा 1 to 3 के बीच में. कल फाइनल है आपने, तो ये सब प्रहरणा अस्माकं तु स्पीड थोड़ा कम करके आना है, बॉडी बिल्कुल स्टेडी बनानी है, चेहरे पर हल्की सी मुस्कान होनी है, जैसे इधर उधर नहीं देखना है, कुछ भी हिलाना नहीं है, और जजेस की आंखों में देख के एकदम जोर से. तो इसकी प्रैक्टिस हम घर में करना चाहिए. तो आईने के सामने अपने आप खड़े होके अपने आप को देख के अपने आप के आंखों में देख के जोर से बोलना है, और थोड़ा सा स्पीड कम भी करना है. ठीक है. ऑल द बेस्ट. यू आर ऑसम. मेमोरी तो बहुत अच्छी बनी है. एक्सेलेंट. और मैंने ऐसे ऐसे पूछा ना, वो ऐसे कुछ नहीं पूछने वाले हैं. मैं सिर्फ मेमोरी को जरा शार्प कर रही थी, उतना ही है. ठीक है. उत्तम औजास्य वीर्यवान के बाद पुरुजित नहीं बोलना है. उत्तम औजास्य वीर्य के बाद हमेशा सौभद्रो ही आना चाहिए. तो उसकी थोड़ी सी प्रैक्टिस होनी चाहिए. ठीक है. चलो. लव यू. बाय. ऑल द बेस्ट. Abhinav, let's Thank come. you. Most welcome, sweet too. Now 1 to 20, right? You also have on Saturday or yours is on Sunday? Saturday. And your timing is? Same. Same. Okay. Let us begin. So everybody now for 11 to 20, 1 to 10 we have finished with Ira, but 1 or 2 verses I might ask from 1 to 10. Let us start with you. Kashyascha. काश्यश्च परमेश्वासः. Okay, so now I am the judge. You are looking into my eyes. Your speed has to go slow and voice has to be loud. Body movement here and there should not happen. Steady body movement. And eyes don't roll here and there, don't look here and there. Eye contact. Throughout eye contact. One small tiny smile and no stress on the face. काश्यश्च परमेश्वासः शिखण्डी च महारथः The धृष्टद्युम्नो विराटश्च Dvitva. Dhrishtadyumno, no. Dhrishtadyumno, tadyumno. धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. The pressure is not on dyu, pressure is on t. Dhrishtadyumno. धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते. सौभद्रश्च महाबाहुः Kuruvruddha. शङ्खान्. Kuruvruddha. Kuruvruddha. कुरुवृद्धः पितामहः. So they won't give a visarga pronunciation. They won't say Kuruvruddha. They will say Kuruvruddha. कुरुवृद्धः पितामहः सिंहनादौ विनद्योचैः शङ्खं दद्मो प्रतापवान्. ततः शङ्खाश्च भैर्यश्च नवानकगोमुखाः सहसैवाभ्यहन्यन्त. सशब्दस्तु मुलोऽभवत्. Ghosha. सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः. धृष्टद्युम्नो Mahaprana. धृष्टद्युम्नो Not drush. Dhrishtadyum. धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. Mulo. मूलोऽभ्यनुनादयन्.
अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम् ततः 13th or 14th? which is which? 13th. Okay. 13th. ततः शङ्खाश्च भैर्यश्च Excellent. Hmm. ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदद्मतुः नानाशस्त्र नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं very good. तदस्माकं विराटश्च number 4 or number 17 awesome. Number 4. विराटश्च सात्यकिश्चापराजित number 4 युधानो विराटश्च Say it loudly, Yudhano. Say loudly in the tune. You will get it. आनो विराटश्च सात्यकिश्चापरा युधानो विराटश्च सर्व एव महारथः युयुधानो विराटश्च विराटश्च द्रुपदश्च द्रुपदश्च महारथः Continue. युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च Okay, the वीर्यवान् 17th Viratascha, let me see. विराटश्च विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च Shura. शूरा महेश्वासाः भीमार्जुनसमायुधि युद्धानो विराटश्च द्रुपदश्च नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थित द्रौपदेयाश्च द्रौपदे 6th or 18th 6th द्रुपदो द्रौपदेयाश्च सर्व एव महारथाः Drupado Draupadeyascha. 6th one. द्रौपदेयाश्च सर्व एव महारथाः Maratha is correct, but it is not Drupado Draupadeyascha. सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः And don't worry, your memorizing is excellent. They don't ask so tough ones, but I'm just preparing in case there is a tie round, in case there is a rapid fire round, in case, God alone knows. No? So only that way we are preparing. This much tough they don't. Today we have decided that we are going to go a little tougher so that our practice is thorough. Okay. You're memorizing excellent. Don't doubt yourself. Continue. सर्व एव महारथाः सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम धार्तराष्ट्रान् धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः Oh, 20th. So you are not going to say Rishikesham. Okay. Yeah. No need to say. Only 20 are there. Okay.
So now between you and Arjun, okay, Arjun, you will say all the odd ones, and Nab will say all the even ones, 1 to 20. Okay, then we will come to Arjun for the rest of that. So start. Arjun, Om Shri Paramatmane. ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः Prathamo, Dvitva, Ath Prathamo. अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय Very good. सञ्जय No, even for him. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता Drupada Putrena, that let it come nicely. द्रुपदपुत्रेण Ah. तव शिष्येन धीमता शिष्येन धीमता तत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः केतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं पुरुवृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानक गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यौ हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रन् Devadatta? धनञ्जयः Ah. धनञ्जयः पौण्ड्रधमौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयौ राजा
कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वास Again. काश्यश्च परमेश्वासः शिखण्डी च Not to that kashyascha, when that sh and cha you're saying, not to roll the tongue. It should be heard correctly. Like second time you said परमे kasyascha. काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः Again. द्रुपदो द्रौपदे Drupado only. द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् First Pruthak was not correct. पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो Again, Nabhascha. पृथिवीं चैव Tha. पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य ऋषिकेन् तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथौ स्थापयमेच्युत स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् Pressure. अस्मिन् रणसमुद्यमे योत्स्यमाननवेक्षेऽहम् योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत Pronunciation. गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् दीक्षिताम् उवाच पार्थ पश्येताम् समवेतान् कुरूनिति Very good. I'm going to ask for the memory. Nab, excellent. Well done. Eid also well done. If you want to go, you can leave now. See you tomorrow for the final practice. I want both of you to stand in front of the mirror, slow down the speed, try to get a smile on the face. And I'm going to upload this, right? So you come back to your portion and see where you got stuck. You see yourself, then that will remain as a memory. Now, if I'll ask you, say, work on wherever you have paused, that you will not understand. But when you watch yourself on that video, then you will, and that will register faster. Okay. So as soon as this is uploaded, I'll post the link. You have to figure out today where all you went wrong and improve that and come tomorrow. Okay, Nab? Excellent. See you. Hari Om, Nab. Hari Om, Ira. I can see Ira's shadow. She's sitting there, right? Okay, fine. Hari Om. Let's begin. Arjun. Okay, for you. Hrishikesham.
ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत रथं यावधे स्थापयमेच्युत रथं स्थापयमेच्युत काश्यश्च काशश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः पर्याप्तम् अपर्याप्तं no तद् only पर्याप्तम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु दिव्यौ भवन् दिव्यौ शङ्खौ not दिव्यौ प्रदध्मतुः पाञ्चजन्यौ हृषीकेशः देवदत्तं धनञ्जयः धनञ्जयः again देवदत्तम् onwards देवदत्तं धनञ्जयः पाञ्चजन्यम् onwards पाञ्चजन्यौ हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोधरः पुत्रो कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च वीर्यवान् There are two Viryavans, 5 or 6. 5 Viryavan Purujit Kunti Bhojascha Shaipyascha Narapungavaha Yudhamanyuscha Vikrantah Uttamaujash द्रौपदेयाश्च 18 or 6. 18 द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्राश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् विराटश्च There are two Viratashas. 4 or 17. 4 युयुधानो विराटश्च धृपदश्च महारथः धृष्टकेतुश्च किदानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैप्यश्च नरपुङ्गवः ध्वजः कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं ददा वाक्यम् इदमाह महीपते अर्जुन प्रतापवान् ततः शङ्खाश्च भैर्यश्च They don't have so difficult. This was the tough one. Well done. गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते भारतराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् Start from there.
कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे. Okay. भीष्मद्रोणप्रमुखतः एवं No, no, no. योत्स्यमानान् योत्स्यमानवे Start again from Kairmaya. You start again. सह योद्धव्यम् अस्मिन् Yodhavyam. योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्षेऽहम् य एतेऽत्र समागताः कैर्मय धार्तराष्ट्रस्य Mahaprana. राष्ट्रस्य दुर्बुद्धेः युद्धे Thapayitva. स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां समहीक्षितां तां ताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति. Excellent. Well done. Memorizing part excellent. Small pronunciations are there, but that you will make it up. You have it on Sunday, right? Not on Saturday. Yeah, 1 o'clock. Sunday, right? I requested mine also to keep along with them in the email. They said, okay, you can tell the volunteers. Because 3 o'clock, I cannot come back. I have another rehearsal. Hmm. So, No, but it is on Sunday, right? Not Saturday. both of us on Sunday, yes. Okay, so then we have one more Saturday if you need to. So now what will happen? I'll tell few things. Today your hand position was excellent, speed was excellent, volume was excellent. But when you repeat, then they will cut the mark. So you cannot come back and repeat that line. So in first shot only it has to go correct. Like Mahikshitham, then you came and Mahikshitham, you said. So if you will come back and correct it, points will get deducted. First time itself. But if you are doing it in one go, then your points are full. And where this will affect in the final total, if somebody else has not come back and corrected, then the prize is that person will get. So for your every repeat, so judges has not corrected you. You yourself has self-corrected, which is good, which is a bonus point. But you have corrected. So there is one small deduction of point happening over there. So now So you you're so you should not repeat in one first time itself. It should continue and not No. repeat. no. You have to correct it. Mistake at You, all. because if you will not correct, then judge will correct. If judge correct, then more point deduction. Yeah, correct. Self-correct is less point deduction. But if self come correct imperfect, you don't have to correct, then there is no point deduction. So we want no point deduction. Okay. Okay. So you self-correcting is fantastic, better than the judge correcting you. If judge gives a clue, if judge has to tell something, if they give any instruction, that means the point is gone. So make sure you are not giving them any chance to talk. So make sure that whatever you talk is once and for all. There is no second comeback. So So when that will have to practice in sitting in front of the mirror. So you select first 5 verses, 6, 10 verses, 15 verses. You select like that, make a group of 5. Then after you practice 5 verses thoroughly, then you make 10. You've made the chit box. Pick up one chit. Let us see. what the This is not yours. not mine. It's also It has until 47 also. What is the word tell? Partha. Guracha Partha Pashe. What? Guracha Partha Pashetan. Gudacha. Wait, no. It's in the 25th one. I know that. Yeah. But there is no word Gudacha. No?
उवाच पार्थ पश्येतान् समवेतान् कुरुनिति. I'll take one more. Yes. Samaveta. What is it? Samaveta. But there's two. Samavetan. Samaveta is Samaveta. only one. समवेतायुयुत्सवः मामकाः पाण्डवांश्चैव किमकुर्वत सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् Oh, Samavetan word is different and Samaveta word is different. Good. Okay. Well done. Well prepared. Keep on practicing. When we have, I'll see in Saturday how I can accommodate one, but otherwise tomorrow would be the last. You want to try one more? Huh? One is different. Krishna. I wrote for my. Well done, darling. I'm so proud of you. शैप्यश्च नरपुङ्गवः. नरपुङ्गवः स्वर्ण. शैप्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान्. उत्तमौजाश्च वीर्यवान्. Not Mahaprana Jha. Alpa Prana Ja. Uttamaujaschcha, not Jhascha. च वीर्यवान् पुरुजित् कुन्ति भोजश्च शैप्य. Uttamaujaschcha Viryavan then? Focus. with सौभद्रो द्रौपदेय. So this we'll have to, this make in mind Thara. If you have said Uttamaujaschcha, Saubhadra only has to follow. Purujit cannot follow over there. Okay. वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव Why there is a lazy pronunciation? Saubhadro Draupadeyascha Balam. द्रौपदेयाश्च सर्व Yascha. याश्च Sure सर्व should be also heard and cha should also be heard, and there should be power for both of them. There is no compromise in the balam that you give to that alphabet. सर्व एव महारथाः. Good. Awesome, darling. Bless you. See you tomorrow. Hari Om. Okay, Hari Om, ma'am. Oh, can you connect with that? Oh, you connect and give me both. I can't. Okay, Padmini ji, all set and ready. So now first we will read from where they left. They read till 25. I hope both of you followed. So now all even numbers Padmini ji take, all odd numbers Ramya ji take. 26 to 47, let us finish. And the last 9, Ramya will do them. Okay, let's start. Tatra Pashat. तत्र पश्यत् स्थितान् पार्थः पितॄनथा पितामहान् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखियुस्तथा तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्. Again, what? दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्. Siddhanti for Ramya, 29. इदन्ति मम गात्राणि मुखं च शुष्यते वेपथुश्च Only, not they. इदन्ति मम गात्राणि. What happened? You disappeared. What happened? Okay. You leave it. And now I'm visible.
Where Hmm. is it? Sorry. Let me go together. Okay. Hariom ma'am. Hariom, darling. Okay. He wanted the laptop, so he connected another device and gave it to me. Okay. Sorry. Vepatushcha sharire me No. roma You start from Sidanti. Sidanti mama gatrani mukhancha parishushyati Vepatushcha sharire me romaharshascha jayate. गाण्डीवं त्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे. न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा जीवितेन वा sorry येषामर्थे. एषामर्थे sorry एषामर्थे Not काङ्क्षित येषां, येषां, येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे त इमेव स्थिति. स्थिति right त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च. आचार्याः पितरः पुत्राः तथैव च आचार्याः पितरः पुत्राः. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वशुराः पौत्राः शालासम्बन्धिनस्तथा Visarga, shala sambandh, so should happen. शालासम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नु मही कृते. Dha, Mahaprana. निहत्य धातराष्ट्रान्नः का प्रीतिः सा जनार्दन Priti sat, no, syat. का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनौ हि कथं हत्वा सुखिनः स्याम माधव. Very good. यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् Mitradrohe, one pitva is there. Mitradrohe. मित्रद्रोहे च पातकम् कतन्न ज्ञेयमस्माभिः Bhihi. Visarga. पापादस्मभिः कतन्न ज्ञेयमस्माभिः. Kathastha Mahaprana. Kathan nadneya na is dvitva. Kathan nadneyamasmabhihi. कथन्न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन. कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः Dharma sanatanaha. Visarga so should happen. धर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत
अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः त्रिषु दुष्टासु त्रीषु त्रिषु स्त्री स्त्री त्रि ओ, स्त्री स्त्रीषु त्रिषु दुष्टासु वाश्ने स यंत्र स्त्रीषु दुष्टासु त्रिषु दुष्टासु not त्रिषु दुष्टासु स्त्री huh? स्त्री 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 I'm telling स्त्रीषु दुष्टासु वाश्नेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां sorry, वर्ण वर्णसङ्करकारकैः कारकैः उत्साह उत्साद्यन्ते again जातिधर्माः उत्साद्यन्ते उत्साद्यन्ते जातिधर्माः धर्मः महाप्राण धर्माः start again उत्साद्यन्ते उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां धर्माणां उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन लोभेन भ महाप्राण यद्राज्य और यद्राज्य सुखलोभेन लोभेन भ महाप्राण लोभेन start again यद्राज्य सुखलोभेन हन्तुं स्वजन मद्युताः हन्तुं स्वजन मुद्यताः यदि मामप्रतीकारम् अशस्त्रमुशस्त्रपाणयः पाणयः धातराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् वेरी गुड संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः. Good. Okay, so more or less pronunciations are much better. Now let's do the memory part. We'll start with the Ramyaji. Yadyapya. Today you have done till how much? 45. 45. Good. And for you? 47. Okay, good. Fine. Let's start. Yadyapyete. यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् Prapashyadbhir. कुलक्षये Prapashyadbhir. I think I was not there. Hello, can you hear me? Now yes. Prapashyadbhir. प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां
वर्णसङ्करकारकैः प्रदुष्यन्ति कुलस्त्रियः. प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो सङ्करो करया सङ्करो नरक. sorry नरक. संकरो नरकायै. नरक. okay सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः युयुत्सुं युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेपथुश्च not shushyate. That time also you said shushyate. Shushyati. ती sorry वे मुखं च परिशुष्य वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् भ्रमतीव च मे मनः sorry त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमति मे महाप्राण. वस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि राज्यं भोगाः. राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे तैमेव स्thi महाप्राण त अल्पप्राण. तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च एषामर्थे काङ्क्षितं नः no sorry this one only we just finished Yes. आचार्या तैमेव स्थिता युद्धे from there you start. तइमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः शालासम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नु मही कृते लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं Again, another one. कुलक्षयकृतं दोषम्. Another one. यद्भिर्जनार्दन किन्नो राज्येन किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा एषामर्थे काङ्क्षितं नः अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय नरके नियतौ वासः भवतीत्यनुशुश्रुम. Okay, good. So what has happened? Memory is there. Alpaprana Mahaprana is still happening. Work on that aspect. Okay. And chits only is the way, no other way. And more practice is needed. Okay. So you said you are done till 47, right? Yes. Okay. Let us start. Yadrajya. यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुं स्वजनं यद्राज्यसुखलोभेन हन्तुं स्वजनं स्वजनमुद्यताः उद्यताः
यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः Hmm. धातराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच Dharme nashte. धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय Swajanam. Swajanam. स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे Sa ime. त इमे वस्थिता युद्धे Vasthi. त इमे वस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः Hmm. तथैव च पितामहाः Tan माता samikshya. तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धुनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् Swajanam ahave. स्वजनमाहवे Hmm. Nakangshe. न काङ्क्षे विजयं कृष्ण Vijayam no. Vijayam Krishna. न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च राज्यं Inno सुखानि rajye. किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा Hetoh kinnu. हेतुः किन्नु महि कृते निहत्य धातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन Papadasman. पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन Patanti. पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां Ha. वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः Kshemataram. क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुन साङ्ख्ये रथो Not Sankhye. Sankhye. एवमुक्त्वार्जुन साङ्ख्ये Not sa. Sa. Sankhye. साङ्ख्ये Not sa. Not sa. Sa. Yes. Sa. साङ्ख्ये Sa. Sa. स Ha. Sankhye. साङ्ख्ये Don't say ah. Don't open the mouth. Cut shut Sank- the mouth. साङ्ख्ये Sa. Sa. साङ्ख्ये Sankhye. साङ्ख्ये Evam uktva Arjuna Sankhye. एवमुक्त्वार्जुन साङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः Memory part is there. Pronunciation still has to happen. And one or two lapses of memory, in that 31 to 32, like that. There you check a little bit. That uvacha, that is coming, that you will need to work out. Otherwise, good. You have memorized it. So congratulations. First step, take it. Good. So tomorrow also we will be Yeah, Saturday. improved a little bit.
So Um, much. Excellent. Very okay. nice. Very nice. Of course, yes. So, Anna, tomorrow we have one more session. Saturday, I'm not sure. I'll put that in the group tomorrow. Aradhya. Hmm. One more thing here. Okay. So we will catch up tomorrow then. So practice today very well, and until tomorrow, you have some more time. So definitely practice. Let's end the session. Oh. Oh. Thank you. See you all tomorrow. Thank you, Ji. See you. Thank you. Aradhya, so cute to see you with that mask. Oh, it's not Aradhya. I thought it was Aradhya. Say Hari Om. Hari Om, darling. Is this the mask talking or Aradhya talking? Hari Om ji. So sweet. She's.